श्रीमहालक्ष्मी अष्टकम् नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मीन्नमोस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःखहरे देवि महालक्ष्मीं नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मीं नमोस्तु ते आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी योगज्ञेयोगसम्भूते महालक्ष्मीं नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मीन्नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्मातः महालक्ष्मीन्नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्थिते जगन्मातः महालक्ष्मीन्नमोऽस्तु ते महालक्ष्मष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन् नित्यं महापापविनाशनं द्विकालं यः पठेन् नित्यं धनधान्यसमन्वितः त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्नावरदाशुभा श्रीमहालक्ष्मी अष्टक नमस्ते स्तु महामाये श्रीपीठेसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करे सर्वपापहरे देवी महालक्ष्मीन्नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःखहरे देवी महालक्ष्मीन्नमोऽस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मीन्नमोऽस्तु ते आद्यन्तरहिते देवी आदिशक्तिमहेश्वरी योगज्ञेयोगसम्भूते महालक्ष्मीं नमोस्तु ते स्थूलसूक्ष्ममहारौद्रे महाशक्तिमहोदरे महापापहरे देवी महालक्ष्मीन्नमोऽस्तु ते पद्मासनस्थिते देवी परब्रह्मस्वरूपिणी परमेशी जगन्माता महालक्ष्मीन्नमोऽस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगस्तिते जगन्मातः महालक्ष्मीन्नमोऽस्तु ते महालक्ष्मष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पठेन् नित्यं महापापविनाशनं द्विकालं यः नित्यं धनधान्यसमन्वितः त्रिकालं यः नित्यं महाशत्रुविनाशनं महालक्ष्मीर्भवेन् नित्यं प्रसन्ना शुभा